विश्वे वैदिकधर्ममर्ममहिमा सत्सङ्गविस्तारकम् वात्सल्यं करुणा अहो जनजने आकर्षणम् अद्भुतम् दासत्वं गुरुभक्तिनित्यभजनम् संवादिता साधुता नारायण स्वरूप स्वामी प्रमुखम् वन्दे गुरुं मुक्तिदम् दिव्यं सौम्यमुखारविन्द सरलम् नेत्रे अमीवर्षणम् निर्दोषं महिमामयं सुहृदयम् शान्तं समं निश्चलम् निर्मानं मृदु दिव्यभाव सततम् वाणी शुभा निर्मला वन्दे केशवजीवनं मम गुरुम् स्वामी महन्तं सदा। ॐ श्री अक्षरपुरुषोत्तमाय भक्तमण्डलसहिताय ब्रह्मस्वरूपाय प्रमुखस्वामी महाराजाय प्रकटब्रह्मस्वरूपाय महन्तस्वामी महाराजाय च इमं मन्त्रपुष्पाञ्जलिं समर्पयामि।